दगे दमिधा जनानां प्रतिधेनुमिवायते मुखार्ब्रह्मो जवाय प्रभयामुजिहानाः प्रभानवः शिरसे नाकवचो श्रुति स्वाहा मूलानन्देवो वरदिं हृदया वैश्वानरमृतया जातमग्निं कविगं सम्राजमदधेन जनानामासन्ना भाद्रञ्जनयन्तु देवाः शिकायै वखड मरमाणि देवरमणा चादयामि सोमस्वाराजामृतेनान्वस्ताम् उरोर्वरीयो वर्णते गृणातु जयन्तन्त्वानुसेवा वदन्तु कवचाय ॐ विश्वदक्षरत विश्वतोमुखामि रदतिनिभं चारुचन्द्रावतंसं रत्नादिकल्पूजलाङ्गं मृदुङ्गराभीतिरास्तां विश्वाद्यं विश्ववन्दं निखिलमयहरं पञ्चवक्त्रं त्रिनेत्रं दक्षो सङ्गनिसङ्गकुञ्जरमुखं प्रेणाकरेणां निशन् वामोरिस्तिवल्लभाङ्गहृदयम्